प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्दरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्री नारदपुराण संकटनाशन नाम श्री गणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्दरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्री नारदपुराण संकटनाशन नाम श्री गणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्दरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्री नारदपुराण संकटनाशन नाम श्री गणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं
स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं, नवमं बालचन्द्रं च दशमं तु विनायकम्, एकादशं गणपतिं द्वादशं तु गजाननं, द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः, न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यं, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रं, मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे, संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत्, तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ इति श्री नारदपुराण संकटनाशन नाम श्री गणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं, भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं, नवमं बालचन्द्रं च दशमं तु विनायकम्, एकादशं गणपतिं द्वादशं तु गजाननं, द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः, न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यं, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रं, मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे, संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत्, तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ इति श्री नारदपुराण संकटनाशन नाम श्री गणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं, भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं, नवमं बालचन्द्रं च दशमं तु विनायकम्, एकादशं गणपतिं द्वादशं तु गजाननं, द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः, न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यं, धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रं, मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे, संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत्, तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ इति श्री नारदपुराण संकटनाशन नाम श्री गणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं, भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं,
तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यं आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च
सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम्
एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्री नारदपुराण संकटनाशन नाम श्री गणेश स्तोत्रं संपूर्णम्। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्री नारदपुराण संकटनाशन नाम श्री गणेश स्तोत्रं संपूर्णम्। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्री नारदपुराण संकटनाशन नाम श्री गणेश स्तोत्रं संपूर्णम्। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः
न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यं धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे, संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत्, तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्री नारदपुराण संकटनाशन नाम श्री गणेश स्तोत्रं संपूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं, भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं, नवमं बालचन्द्रं च दशमं तु विनायकम्, एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः, न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यं धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे, संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत्, तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्री नारदपुराण संकटनाशन नाम श्री गणेश स्तोत्रं संपूर्णम्। प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं, भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं, नवमं बालचन्द्रं च दशमं तु विनायकम्, एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः, न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यं धनार्थी लभते धनं, पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे, संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत्, तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्री नारदपुराण संकटनाशन नाम श्री गणेश स्तोत्रं संपूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं, भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं, तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं, लम्बोदरं पञ्चमं च षष्ठं विकटमेव च, सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं, नवमं बालचन्द्रं च दशमं तु विनायकम्, एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः, न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यं धनार्थी लभते धनं,
पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धम्यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धम्यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धम्यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे
संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणशङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं पतेन्दरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणशङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं पतेन्दरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणशङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं पतेन्दरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत्
तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम् भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र संशयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति
श्रीनारदपुराणसङ्कटनाशन नमः। नाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम्। भक्तावासं स्मरे नित्यं आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं। तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं। नवमं बालचन्द्रं च दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः। न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यं धनार्थी लभते धनं। पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे। संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशन नमः। नाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम्। भक्तावासं स्मरे नित्यं आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं। तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं। नवमं बालचन्द्रं च दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः। न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यं धनार्थी लभते धनं। पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे। संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशन नमः। नाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकम्। भक्तावासं स्मरे नित्यं आयुत्कामर्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं। तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं। नवमं बालचन्द्रं च दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं तु गजाननं। द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः। न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम्। विद्यार्थी लभते विद्यं धनार्थी लभते धनं। पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं। जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे। संवत्सरेण सिद्धिं च लभते नत्र संशयः। अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशन नमः। नाम श्रीगणेशस्तोत्रं सम्पूर्णम्।
शिरसादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणशङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणशङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथास्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणशङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुत्कामर्थसिद्धये
प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परं विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्। ॐ प्रणम्यं शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यं आयुत्कामर्थसिद्धये प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं
लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथा स्तनं नवमं बालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननं द्वादशतानि नामानि त्रिशिन्धं यं पतेन्नरः न च विघ्नं भयं तस्य सर्वसिद्धिकरं परम् विद्यार्थी लभते विद्यं धनार्थी लभते धनं पुत्रार्थी लभते पुत्रं मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं सद्भैर्मासन् फलं लदे संवत्सरेण सिद्धिं च लभते नत्र सञ्चयः अष्टाभ्यो ब्राह्मणेभ्यश्च लिखित्वा या समर्पयेत् तस्य विद्या भवेत् सर्वगणेशस्य प्रसादतः। ॐ इति श्रीनारदपुराणसङ्कटनाशननाम श्रीगणेशस्तोत्रं सम्पूर्णम्।